नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवध नाटकस्य प्रश्नोत्तरस्य चतुर्दश भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। मानीकः अहंकारी रावणः। कामशास्त्रे कति कलाः सन्ति? चतुष्षष्टि कलाः। वैनायकाः कः? गाणपतम् अथवा विनायकाः। विषाणं किं? शृंगम्। अन्यपक्षे दन्ताः। विनायकस्य एकदन्तं कः उत्पाटयत्? रावणः। एकदन्ताः कः? विनायकाः। कस्मात् कारणात् विनायकस्य दन्ताः नैव प्ररोहत्? रावणोत्पाटन कारणात्। रावणात् अतिरिच्य केन सह युद्धकरणावसरे विनायकस्य एकदन्ताः नष्टाः अभवत्? परशुरामेण सह। निशान्तः अस्यार्थः कः? प्रातःकालः। नारीणां परिधानं कः अकम्पयत? पवनः। लोलचक्षुः कः? रावणः। अपराधी कः? रावणः। अपराधं कः आचरत्? रावणः। सुराः के देवाः? नारीणां जङ्घोपरि कस्य दृष्टिः आसीत्? रावणस्य। सतृष्णाः दृष्टिः कस्य आसीत्? रावणस्य। तिरस्कृत शब्दस्यार्थः कः? पराभूताः अथवा निंदा। वाष्पं किं? अश्रु अथवा विश्वासः। तनुतपात् कः? अग्निः। धूमः कस्मात् उत्पद्यते? अग्नेः। आधीजः कः? मानसिक कष्टं। कृशाणुः कः? पावकः अथवा अग्निः। धूमं कः धरति? अग्निः। धूम्रवर्णं कः अधरत्? रावणः। मर्म इत्युक्ते किं? चित्तम्। द्विजिह्वः कः? सर्पः। अन्यपक्षे पिशूनः। अजिह्वः कः? कुटिलः तथा सरलश्च। भुजङ्गः कः? सर्पः। अन्यपक्षे वीटः। इद्धम् इत्युक्ते किं? दिक्तम् अथवा उग्रम्। इद्धः कः आसीत्? रावणः। कटस्थलम् इत्युक्ते किं? गण्डस्थलम्। दानवारी किं? गजमस्तक निःसृतजलम्। कति दिग्गजाः सन्ति? अष्टौ। आतङ्कः इत्युक्ते किं? भयम्। अभीक्ष्णम् इत्युक्ते किं? अत्यन्तम्। सुरेन्द्रः कः? इन्द्रः। अनिलः कः? पवनः। चन्दनस्य पर्यायपदं किं? गन्धम्। कामज्वरेण कः पीडितः आसीत्? रावणः। रावणः कस्य सुरस्य अङ्गनाः बन्दिनम् अकारयत्? इन्द्रस्य। देवाङ्गनानां निःश्वासेन कः आनन्दम् अन्वभूत्? रावणः। रावणः केन जलेन सन्तुष्टो नाभूत्? चन्दन मिश्रित जलेन। के सर्वे रावणस्य कुटुम्बिताम् अगच्छन्? ऋतवः। स्त्री ऋतवः पुरुष ऋतवः के भवन्ति? स्त्री ऋतवः ग्रीष्म
हेमंत शिशिराः भवन्ति पुरुष ऋतवः वर्ष शरत वसंताः भवन्ति स्त्री पुरुष ऋतुभिः सह कः भावः प्रतीयते दाम्पत्य भावः अमानवः कः श्रीरामः अजः कः ब्रह्मा जानकी का सीता मानैकधना कः रावणाः तथा मानिनाः कीदृशः भवन्ति मानैकधनाः भवन्ति जानकीं कः अपाहरत् रावणाः मानी पुरुषाणां मुख्यं धनं किम् अभिमानाः दशरथः कः श्रीरामस्य पिता कैकेय्या पतिः कौसल्यायाः पतिः सुमित्रायाः पतिः च भवति दाशरथी कः श्रीरामः वनितापहारी कः रावणाः पयोधिः कः समुद्रः लंकाम् एत्य रावणं कः अमारयत् श्रीरामः रावणस्य पुर्याः नाम किं लंकापुरी अद्य एतावत् पर्यन्तं चतुर्दश भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः पंचदश भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।